नमस्कार मित्रों, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। मित्रों, मेरे चैनल पे यदि आप पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे कि गुरुजनों का विशिष्ट व्याख्यान, शास्त्रों का पंक्तिशः अध्ययन का वीडियो जैसे ही हम अपलोड करें वो तत्क्षण आपको नोटिफिकेशन के रूप में प्राप्त हो जाए। अपने इष्ट मित्रों को भी वीडियो शेयर करें जो संस्कृत अनुरागी हैं, जो विश्वविद्यालय महाविद्यालय के जो छात्र हैं, उन सबको, जो प्रतियोगी छात्र हैं, सबको इस अधिक से अधिक लोगों के पास लाभ मिले। मित्रों, आज के जो विशिष्ट वक्ता हैं, उस विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल की तरफ से, अपने पूरी टीम की तरफ से उनका हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए मित्रों, हम चलते हैं एक विशेष व्याख्यान की तरफ। धन्यवाद मित्रों। अहम सर्वेशः अद्य सरल संभाषण संस्कृतस्य महत्त्वम् आवश्यकता च इति विषयः अस्ति। संस्कृतशौर्य इति ग्रुप् अस्ति, यः एतं विषयं मह्यं प्रदत्तवान्। तस्मिन् विषये अहं यथासम्भवं वक्तुं प्रयत्नं करोमि। तो प्रथमः शब्दः अस्ति सरल। सरल संभाषण, संभाषणम् इत्यस्य अर्थः वार्तालापः। नाम सरलं नाम किम्? सरल शब्दस्य परिभाषा यदि सामान्यरूपेण पृच्छामः तर्हि तस्य अर्थः एषः एव यत् सकल जन अवगमन भाषा सरला भाषा। सकल जन नाम संपूर्ण जनानां, नाम संपूर्ण विश्वे ये केऽपि जनाः सन्ति, प्रत्येकं जनः मम भाषां श्रुत्वा यदि अवगच्छति, तस्य अवगमनं भवति, तर्हि सा भाषा सरला अस्ति। यदि सामान्यरूपेण पृच्छामः भारते वा विश्वे वा सर्वोत्तमा सरला भाषा का अस्ति, तर्हि अधिकाधिक जनाः वदन्ति हिंदी अथवा आंग्लम्। आंग्ल, यदि भवान् आंग्लभाषया सम्भाषणं कर्तुं समर्थः भवितुम् इच्छति, तर्हि न्यूनातिन्यूनं 700 शब्दानां संग्रहः आवश्यकः, अथवा ततोपि अधिकं क्रियापदानां शब्दानाम् आवश्यकता भवति। किन्तु संस्कृत भारती द्वारा एकः पाठ्यक्रमः निर्मितः अस्ति, यस्मिन् पाठ्यक्रमे केवलं 250 शब्दाः, 250। यदि भवान् 250 शब्दान् ज्ञातुं समर्थः भवति, तर्हि सामान्य वार्तालापं कर्तुम् अपि भवान् समर्थः भवितुम् अर्हति। इदानीं संस्कृतं सरलं वा कठिनं वा इति यदि प्रश्नं कुर्मः, तर्हि समाजे सामान्यरूपेण जनाः संस्कृतं कठिनम् इति वक्तुम् अर्हन्ति। कारणं, यत्र कुत्रापि समाजे ये जनाः भवन्ति, तेषां करणे संस्कृत शब्दानाम् अभावः। शब्दानाम् अभावः नास्ति, किन्तु इदं संस्कृतम् अस्ति इति ज्ञान अभावः। नाम ते सर्वदा नामानि वदन्ति,
राम कृष्ण सीता ललिता सुधा मंदिरम गृह विद्यालय एते सर्वे तु संस्कृतशब्दाः एव सन्ति, प्रातिपदिकशब्दाः सन्ति। किन्तु एते शब्दाः संस्कृतशब्दाः सन्ति इति ते न चिन्तयन्ति, न कोऽपि तान् वदन्ति। ते चिन्तयन्ति वयं तो हिन्दीं वदामः, हिंदी भाषायाः जननी तु संस्कृतमेव। तर्हि सरलं कठिनं नाम एकं भवति। इदानीं वयं वदामः सरल संस्कृतं, तो सकल जन अवगमन भाषा सरला भाषा इति तो सरलं नाम सकल जन अवगमन भाषा सरला भाषा। इदानीं संस्कृतं सरलं वा सरलीकरणम्, इदानीं संस्कृतम् अपेक्षितं, किन्तु सरलं संस्कृतं वा सरलीकरणं संस्कृतम् इति प्रश्नः आयाति। पुरतः प्रश्नाः भवन्ति। इदानीं द्वयोर्मध्ये भेदः कः? सरल संस्कृतं, सरलीकरणं संस्कृतं। सरल इदानीं यथा सामान्यरूपेण पृच्छामः चेत् जनाः वदन्ति सरलीकरणं संस्कृतं। तो सरलीकरणं संस्कृतं न, सरलीकरणं नाम यद् नास्ति तत् करणं सरलीकरणं। नाम संस्कृतवाङ्मये यद् नास्ति तस्य भवान् सृजनं करोति, किन्तु तस्य भवान् सरलं कर्तुं शक्नोति। यथा सरलीकरणं नाम यथा एतत् एषा नाम इदं पत्रं समूलम् एतत् नष्टं करोति इति सरलीकरणं। नाम विदारणं, स्वच्छीकरणं नाम यत् स्वच्छं नास्ति तत्र स्वच्छताकरणं नाम स्वच्छीकरणम्। एवं चि प्रत्ययान्तः शब्दाः सन्ति, तान् योजयित्वा एतेषां शब्दानां निर्माणं भवति। उष्णीकरणं नाम जलस्य स्वाभाविकी प्रक्रिया अस्ति शीतलता, किन्तु तस्य विकृतिरूपं करोति इति उष्णीकरणं। स्वच्छीकरणं, खण्डीकरणं तथैव अस्ति सरलीकरणं। नाम संस्कृतवाङ्मये यदि नास्ति, नाम पाणिनिद्वारा यद् लिखितं नास्ति तस्य भवान् निर्माणं करोति इति सरलीकरणं। द्वितीयम् उदाहरणं वदामि। यथा रामः रामस्य, कृष्णः कृष्णस्य, गोविन्दः गोविन्दस्य, पिता पितस्य। यदि भवान् पिता पितस्य करोति तर्हि भवान् सरलीकरणं करोति, सरलं न करोति। नाम पिता शब्दः अस्ति, यदि एषः शब्दः कठिनः अस्ति, एतस्य रूपसञ्चालने क्लेशः भवति, तर्हि तस्य स्थाने भवान् तातः तातस्य, जनकः जनकस्य इति कर्तुं शक्नोति। एतत् सरलं, किन्तु तद् नाम यदि भवान् रामः रामस्य, कृष्णः कृष्णस्य, पिता पितस्य करोति तर्हि भवान् पिता पितस्य न भवति। तथापि भवान् पिता पितस्य करोति तर्हि भवान् सरलीकरणं करोति। यतोहि पाणिनिशास्त्रे पिता पितस्य रूपं न भवति। अतः सरलं तु करणीयं, किन्तु सरलीकरणं न करणीयं। संस्कृतवाङ्मये सरलकरणार्थं यत्र कुत्रचित् सन्धिकरणेन यदि सरलं भवति तर्हि सन्धिः करणीयः। समासकरणेन यदि भाषा सरला भवति तर्हि भाषा सरला करणीया। यदि समासं कृत्वा मम भाषा कठिना भवति तर्हि तत्र समासः न करणीयः, तत्र सन्धिः न करणीयः। यथा नास्ति, अत्र सन्धिः करणेन नास्ति इति सरलं भवति। तत्र पृथक् पृथक् न अस्ति इति कारणेन किञ्चित् मध्ये व्यवधानम् आयाति इति कारणेन सर्वेषोऽहं
इति सामान्यजनाः न अवगच्छन्ति, किन्तु पंडिताः ये संस्कृतं जानन्ति, पठन्ति, ये पठितवन्तः ते तु जानन्ति, किन्तु अहं सर्वेशः इति कथनेन अथवा किञ्चित् अभिनयं कृत्वा यदि वयं भावद्वारा वदामः, अभिनयद्वारा वदामः, तर्हि जनाः अवगच्छन्ति। इदानीं वस्तुतः सरलं, कठिनं, उन्नतः, वामनः, स्थूलः, कृशः, एते सर्वेपि शब्दाः सापेक्षशब्दाः सन्ति। परिस्थिति अनुसारं तेषां शब्दानाम् अर्थः भवति। इदानीं यथा अहम् एकं वाक्यं वदामि, ऋभुक्षिः घर्षते। इदानीं ऋभुक्षिः शब्दः समाजे श्रुतः नास्ति। अतः समाजः ऋभुक्षिः शब्दस्य अर्थं न अवगच्छति। यदि अहं भाषायां वदामि चेदपि सामान्यजनाः न अवगच्छन्ति। किन्तु ऋभुक्षिः इत्यस्य अर्थः इन्द्रः। यदि अहम् इन्द्रः घर्षति, युद्धं करोति, इन्द्रः युद्धं करोति इति यदि अहं वदामि, तर्हि प्रायः समाजे ये संस्कृतं पठितवन्तः ते अपि, ये न पठितवन्तः ते अपि एतस्य अर्थम् अवगन्तुं समर्थाः भवन्ति। तस्य नाम एव सरलम्। द्वितीयं वाक्यम् अस्ति, यथा अक्का डिम्भं स्नाति। अक्का डिम्भं स्नाति। इदानीम् अक्का शब्दः समाजे श्रुतः नास्ति। संस्कृतं तु केवलं विश्वविद्यालयेषु वा अथवा मंदिर इत्यादिषु पूजायां, विवाह उत्सवे इत्यादिषु केचन उच्चारयन्ति, वदन्ति, किन्तु उद्याने, मंदिरे वा सर्वसामाजिकस्थलेषु जनाः अधिकप्रयोगं न कुर्वन्ति इति कारणेन शब्दानां श्रवणं न्यूनं भवति। इति कारणेन शब्दाः, ये शब्दाः श्रुतपथे न आगच्छन्ति, श्रवणे अस्माकं न आगच्छन्ति, ते शब्दाः सर्वदा कठिनाः भवन्ति। इदानीम् अक्का डिम्भं स्नाति, अश्नाति अर्थद्वयं भवति, खादति वा पिबति। अक्का इत्यस्य अर्थः भवति माता। इदानीं माता वा जननी संपूर्ण भारते भवान् कुत्रापि वदतु, एकः सामान्य कृषकः वा रिक्शा चालकः वा यः कोऽपि स्यात्, सः माता शब्दस्य अर्थम् अवगच्छति। किन्तु भवान् अक्का केवलं वदति, अक्का इति साहित्यिक शब्दः, भाषायाः मुखद्वयं भवति। अग्रे वदामि अहम्। डिम्भ नाम शिशुः स्नाति, पिबति। डिम्बः जलं, क्षम्यताम्, अथवा दुग्धम्। अक्का नाम माता, एतादृशानां शब्दानां श्रवण अभाव कारणेन समाजः चिन्तयति संस्कृतं कठिनं। समाजे एतादृशी धारणा न स्यात्, तदर्थं सरल शब्दानां प्रयोगः करणीयः। इदानीं भाषायाः मुखद्वयं भवति, एकं नाम सरलम्, एकं नाम प्रौढम्। सामान्य वार्तालापस्य भाषा सरला भवति, किन्तु
साहित्यिकी भाषा या भवति सा भाषा किञ्चित् प्रौढा भवति। अतः डिम्बा इत्यादिकम् अक्का वा डिम्बा वा एते सर्वे शब्दाः साहित्यिकशब्दाः। अतः व्यवहारे व्यवहारिकशब्दानां प्रयोगः करणीयः। उदाहरणार्थं हरिः इति कथनेन विष्णोः ज्ञानं भवति। सामान्यरूपेण हरिः यदि वयं वदामः तर्हि विष्णुः, किन्तु समाजे कश्चित् सर्पः गच्छति वा वानरः कूर्दति और भवान् यदि समाजं गत्वा वदति हरिः सर्पति, कश्चित् सर्पः गच्छति एवं, तर्हि भवान् सर्पस्थाने हरिः शब्दस्य प्रयोगं करोति, तर्हि कश्चित् यः संस्कृतं न जानाति सः उपहसति। तथा च कदाचित् सः उन्मत्तः अस्ति इति एषः इति अपि वक्तुमर्हति। अतः समाजे येषां शब्दानां प्रचलनम् अधिकम् अस्ति, ये जनाः अधिकाधिक शब्दानां प्रयोगं कुर्वन्ति, तादृशानां शब्दानां प्रयोगं कृत्वा अस्माभिः भाषायाः प्रयोगः करणीयः। मम एकः विषयः आसीत्, कश्चित् अहम् उक्तवान् भाषा सुखा सरला, तो कश्चित् उक्तवान् हिंदी। तत्र अहं प्रश्नं कृतवान्, हिंदी भाषा द्वारा लिखिता अस्ति अथवा मैथिली द्वारा लिखिता एक अस्माकं सुप्रसिद्ध ग्रन्थः अस्ति रामचरितमानसम्। रामचरितमानसे एकस्मिन् वर्गे प्रश्नः आसीत्। तत्र तुलसीदास द्वारा लिखित चौपाई अस्ति, ढोल गवार शूद्र पशु नारी सकल ताड़ना के अधिकारी। द्वितीयमस्ति, प्रात ले ही जो नाम हमारा, तेहि दिन ताहि न मिलई आहारा। अहं पृष्टवान्, यदि भवान् वदति सर्वोत्तमा सरला भाषा हिंदी अस्ति, तर्हि सामान्यरूपेण अथवा भवता विचारेण एतयोः द्वयोः अर्थः कः? यथा सर्वे वदन्ति तद्वत् सः अपि उक्तवान्, हनुमान् जी वदति, प्रातः प्रातः यः मम नाम स्वीकरोति तस्मै तस्मिन् दिने भोजनं न लभते। तथा च द्वितीयमस्ति ढोलगवार, नाम ढोल अस्ति, गवार मूर्ख अस्ति, पशु अस्ति, नारी अस्ति, तस्य ताडनं करणीयम्। तदा अहं पुनः पृष्टवान्, एषः साहित्यिक अर्थः नास्ति। भवान् यदि एवं वदति तर्हि इत्यस्य अर्थः अस्माकं ग्रन्थेषु लिखितमस्ति, यत्र नार्यस्तु पूजन्ते रमन्ते तत्र देवता। तर्हि तुलसीदासः तावत् बुड्बक् न आसीत् यः नारीणां ताडन विषये वदति अथवा लेखिष्यति। संवारणा नाम ढोलक इत्यादीनां किञ्चित् व्यवस्थितं कृत्वा वादनं करणं। ताडनं नाम भवान् ताडनं करोति चेत् तत् नष्टं भवति। मूर्खाणां कृते अथवा हठीनां कृते किञ्चित् प्रेम्णा वार्तालापकरणेन भवान् किमपि कार्यं कारयितुं शक्नोति इति अर्थः। अनन्तरं द्वितीयम् अहम् उक्तवान्, यदि हनुमतः नाम स्वीकरणेन तस्मिन् दिने यः कोऽपि भोजनं प्राप्तुं समर्थः न भवति, तर्हि तु समाजे हनुमतः पूजनमेव न स्यात्। सम्पूर्ण विश्वे, किं भारते वा विश्वे प्रति अर्ध किलोमीटर् अनन्तरं हनुमतः पूजनं भवति। तस्य विग्रहः अस्ति। कलियुगे हनुमन्तं जनाः बहु पूजयन्ति। तर्हि अत्र सत्यता का?
तर्हि तु हनुमतः विग्रहः स्वीकृत्य क्षेपणीयः। तत्र साहित्यिक अर्थः अस्ति। नाम प्रातः प्रातः यः हनुमतः नाम स्वीकरोति सः तस्मिन् दिने मदिरापानादिकम् अथवा यस्य दुष्प्रवृत्ति दुस्संगति तस्मात् सः तस्य रक्षणं करोति। न वैश्यागमनं वा मदिरापानं करोतु या मांसादिभक्षणं करोति वा, नाम अनिष्टं यद्यत् सः करोति तस्मिन् दिने तत्कर्मणि सः संलग्नः न भविष्यति इति हनुमान् तस्य सहयोगं करोति। तस्मात् सः दूरे भवति तस्मिन् दिने इति साहित्यिक अर्थः। किन्तु सामान्यरूपेण एतादृशः अर्थः भवति। अतः साहित्यिक अर्थः भिन्नः भवितुमर्हति, कदाचित् एवम् अपि भवति। अतः अस्माभिः व्यवहारिकशब्दानां प्रयोगः करणीयः। सरल लघु लघु वाक्यानां संयोजनं करणीयम्। यदि मम भाषां जनाः न अवगमिष्यन्ति तर्हि सः कदापि न श्रोष्यति। अतः भाषा सर्वदा अतीव सरला स्यात्। यथा दक्षिणभारते नीरम् अधिकं वदन्ति, नीरम्। यदि भवान् तत्र वदति नीरं ददातु, सामान्यजनाः अवगच्छन्ति, भवते जलं दास्यन्ति। उत्तरभारते भवान् जलं वदति तर्हि ते जलम् अवगच्छन्ति। अतः प्रान्त अनुगुणमपि अस्माभिः शब्दानां चयनं करणीयं भवति। इदानीम् अस्माकं ग्रन्थेषु अपि तथैव द्रष्टुं शक्नुमः वयं। यथा कादम्बरी ग्रन्थः कुतः आरम्भः भवति, कुत्र तस्य अन्त भवति वाक्यस्य न ज्ञायते, बहु कठिनम् अस्ति। किन्तु तत्रैव अस्ति अस्माकं भज गोविन्दं गोविन्दं भज मूढमते, अतीव सरलरूपेण लिखितमस्ति। पुनः एते सर्वे सापेक्षशब्दाः। नाम इदानीम् अहं किञ्चित् बहु स्थूलः कृशः सरल कठिन, एते सर्वे सापेक्षशब्दाः। उदाहरणार्थं यदि अहम् एक 5 वर्षीयः बालकः अस्ति, तस्मै वदामि भवान् किञ्चित् ओदनं ददातु, तो सः 10 वर्षीयः बालकः अस्ति, तस्मै भवान् कियत् ओदनं दास्यति? एतावत्। यदि सः वदति किञ्चित् ओदनं ददातु तर्हि तावत्। यदि सः 20 वर्षीयः अस्ति अथवा बिहारप्रदेशीयः अस्ति वा बङ्गालप्रदेशीयः अस्ति, यः केवलम् ओदनमेव खादति अधिकाधिकं, सः वदति किञ्चित् ओदनं ददातु, तर्हि भवान् तस्य कृते तस्य किञ्चित् एतावत्। किन्तु कश्चित् गजः अस्ति, गजः, तस्मै यदि भवान् वदति किञ्चित् ओदनं ददातु, तो गजस्य ओदनं नाम तस्य किञ्चित्, तो परिस्थिति अनुसारं तस्य अर्थः भवति। नाम विभुक्षिः घर्षते, हरिः सर्पति, डिम्भः किलालं स्नाति। नाम डिम्भः किलालं स्नाति, डिम्भः नाम शिशुः, किलालं नाम जलं, स्नाति नाम पिबति। किन्तु भवान् सामान्यरूपेण डिम्भः किलालं स्नाति इति यदि वदति, तो समाजे जनाः न अवगच्छन्ति। डिम्भः नाम शिशुः, यतो डिम्भः शब्दः प्रसिद्धः न। डिम्भः शिशुः यदि भवान् वदति, भारते वा विश्वे यत्र कुत्रापि जनाः शिशुः इति अवगच्छन्ति। किलालं जनाः न अवगच्छन्ति, यतो किलाल शब्दः
साहित्यिकशब्दः अस्ति, किन्तु जलं वदति जनाः अवगच्छन्ति। स्नाति पिबति तस्य स्थाने वदति, सरलं नाम एतदेव। किन्तु डिम्बः किलालं स्नाति इति भवान् यदि काश्यां वदतु, हरिद्वारे वदतु, अथवा ये संस्कृतज्ञाः सन्ति तेषां पुरतः यदि भवान् वदति तर्हि तेषां कृते कठिनं नास्ति, तेषां कृते सा भाषा अपि अतीव सरला। अतः अस्माकं भाषा सर्वदा जन अनुगुणं स्यात्। मम पुरतः कीदृशः जनः अस्ति, सामान्यजनः अस्ति वा विशिष्टजनः अस्ति, विशिष्टः अस्ति चेदपि अस्माभिः सर्वदा सरलशब्दानां प्रयोगः एव करणीयः। अहं काश्याम् आसं प्रायः 7-8 वर्षाणि। तत्र बहवः पण्डिताः, तैः सह मेलं यदा भवति स्म, तत्रपि अहं सामान्यशब्दानां प्रयोगं कृत्वा एव तैः सह वार्तालापं करोमि स्म। पूर्वं तु ते किञ्चित् प्रौढभाषया वदन्ति स्म, किन्तु यदा मम सरल शब्दान् श्रुत्वा ते अपि शनैः शनैः सरलशब्दानां प्रयोगं कृत्वा एव मया सह वार्तालापं कर्तुम् आरब्धवन्तः। नाम मम विषयः नाम सरलसम्भाषणस्य महत्त्वम् आवश्यकता च। अद्य अहं केवलं सरलशब्दं स्वीकृत्य किञ्चित् उक्तवान्। इदानीं संस्कृतं कथं सरलम् इतोपि भवितुमर्हति सम्भाषणनिमित्तम्। अतः मम विषयः एव अस्ति सरलसम्भाषणस्य महत्त्वम् आवश्यकता च। यतोहि संस्कृते 2,000 धातवः सन्ति, 200 प्रत्ययाः सन्ति, तथा च बहूनि रूपाणि सन्ति। तेषु अस्माभिः किं किम् अपेक्षितं, किं किम् आवश्यकं, यत्र बहुभारः न स्यात्। यथा पर्वतस्य उपरि आरोहणं करणीयं तर्हि अस्माकं शिरसि यदि अधिकः भारः भवति तर्हि वयं पर्वतस्य आरोहणं सामान्यरूपेण कर्तुं समर्थाः न भवामः। अतः संस्कृतरूपी पर्वतः अस्माकं पुरतः अस्ति। अतः सम्भाषणं करणीयं। संस्कृतवाङ्मयं विशालं, रत्नाकरः इव विशालः, समुद्र इवत् ज्ञानभण्डारः। तस्यां यदि अस्माभिः भाषणं करणीयं, नाम संस्कृतेन यदि सम्भाषणं करणीयं तर्हि तत्र आरम्भे अत्यन्तम् अनिवार्यं किं यत् स्वीकृत्य वयम् आरम्भं कर्तुं शक्नुमः, तथा च सहजतया सम्भाषणं कर्तुं समर्थाः भवेम। सामान्यजनाः अपि सहजतया सम्भाषणं कर्तुं समर्थाः भवेयुः इति तादृशानां विषयाणां, तादृशानां शब्दानां, तादृशानां रूपाणां, तादृशानां क्रियापदानां, तादृशानां लकाराणां चयनं कृत्वा स्वः चर्चां करिष्यामः। अद्य तावदेव। वयं पुनर्मिलामः। नमो नमः। नमस्कारः।